सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। पूर्वं प्रतीपः नाम राजा आसीत्। तस्य 3 पुत्राः देवापिः, शन्तनुः, बाह्लिकः चेति। ज्येष्ठः देवापिः श्वेतकुष्ठग्रस्तः। अतः प्रतीपस्य दिवङ्गतेः अनन्तरं द्वितीयः पुत्रः शन्तनुः सिंहासनम् आरूढवान्। देवापिश्च अरण्यं गत्वा तत्र वसन् तपः चरितवान्। शन्तनुः यद्यपि धर्मेण एव राज्यं परिपालितवान्, तथापि तदीये देशे क्षामस्थितिः समुत्पन्ना। 12 वर्षाणि यावत् वृष्टिः एव न जाता। जनाः नितरां त्रस्ताः। सर्वत्र आहाकारः समुत्पन्नः। क्षामस्य कारणं किम् इति राजा शन्तनुः दैवज्ञान् अपृच्छत्। सर्वं पर्यालोच्य दैवज्ञाः अवदन्, ज्येष्ठपुत्रे सति अपि अनन्तरजः सिंहासनम् आरूढवान् यत् तत् धर्मलोपाय। अयं धर्मलोपः एव क्षामस्य कारणम् इति। मन्त्रिप्रभृतिभिः प्रजाभिः च अहं राजत्वेन चितः। मया स्वयं सिंहासनलोभेन न प्रवृत्तं, तथापि अहं क्षामस्थितेः कारणं जातः। अतीतस्य विषये पश्चात्तापेन न किमपि प्रयोजनम्। अस्य क्षामस्य निवारणाय किं करणीयम् इति भवन्तः वदन्तु इति अवदत् राजा शन्तनुः। देवापिः राज्यम् आगत्य इन्द्रस्य तुष्टये यागं कुर्यात्, ततः क्षामः अपगच्छेत् इति अवदन् दैवज्ञाः। अनन्तरदिने एव शन्तनुः मन्त्रिप्रभृतिभिः सह अरण्यं गत्वा अग्रजं प्रणम्य क्षामस्थितिं निवेद्य, क्षामनिवारणाय भवता राजधानीं प्रति आगन्तव्यम् इति प्रार्थितवान्। यदि मम आगमनेन प्रजानां हितं भवेत् तर्हि अहम् अवश्यमेव आगमिष्यामि इति उक्त्वा देवापिः शन्तनाद्वादिभिः सह राजधानीम् आगतवान्। पुरोहितादीनां निर्देशस्य अनुगुणम् इन्द्रस्य तोषणाय यागः प्रवृत्तः। सन्तुष्टः इन्द्रः वृष्टिम् अकरोत्। सिंहासनाधिकारः न प्राप्तः चेदपि अल्पम् अपि खेदम् अप्राप्नुवन् देवापिः क्षामनिवारणाय राजधानीम् आगत्य यागं निर्वर्त्य प्रजाहितं यत् चिन्तितवान् तदस्ति नितरां श्लाघ्यम्।